गणेशाभ्यां नमः। सुमुखाय नमः। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विघ्नो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो भालचन्द्र गजाननः। द्वादश एतानि नामानि य पठे शृणुयादपि विद्यारम्भे विवाहे च परवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तनस्य जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिप्सिद्ध्यर्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलायस्तनो हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव वेद्याबलं देवबलं तदेव लक्ष्मीपतेतेन्द्रयुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः। यत्र योगीश्वरः कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूतिर्धूर्वा नीतिर्मतिर्ममः। अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं। सर्वेष्वारम्भकार्येषु त्रिभुवनेश्वरा देवादिशन्तु नासिद्धिं ब्रह्मेशा न जनार्दनः। विश्वेशं माधवं दण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगां भवानी मणिकर्णिकां। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सिद्ध। स्वस्ति श्रीमन्महागणाधिपतये नमो नमः। दुर्वांकुरानक्षतान् पत्रपुष्पान् समर्पयामि नमस्करोमि प्रणमामि अनन्तकोटि नमस्काराञ्जलिं समर्पयामि। भगवान् श्री गणेशाय नमो नमः।